जगेशो भेदपृष्टि प्रदायिनी बन्धिस्थिते सदा देवी प्रसिद्धा सुभरतले स्वाहायि सन्तुष्टानुनाभवः ॐ भूर्भुवस्सुमातर सर्वभूतानां पूजितास्त्वं सुरासुरै नित्यं प्रसादं कुरु तन्मातृभैवै नमो नमः मातः सन्तुष्टावरणः ॐ लोकमातृवतानां मातृपुष्टि प्रदायिका अस्मिन् यज्ञे सदा त्वयं मातृवत् परिरक्षिता लोकमातर सन्तुष्टावरणः ॐ हृदे त्वं सर्वजगेषु पूजितासुरासुरे मम पृष्ठे कुरु स्वसु गृहीते भोजनम् भूते सन्तुष्टावरणः ॐ पृष्ठिरात्मं सदा देवी यज्ञपृष्ठे विवर्धये वन्दितासि महाभागे पृष्ठे त्वं प्रमागमन् पृष्ठे सन्तुष्टावरणः ॐ हेमे त्वं सर्वभूतानां ऐक्यव्यापी सदा समाजपयामि त्वं मम यज्ञं विवर्धय समायि सन्तुष्टावरणः ॐ देवी भ्रमा आत्मलोकायि सन्तुष्टावरणः ॐ प्रजनमस्तिष्ठो पुरन्ध्ये प्रदायि तस्मात् मम यज्ञे Hey.